ॐ हिरण्याभरणां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्देयं नामस्वं पुरुषानः अश्वपूर्वानर्धमत्यामस्ति नाद प्रबोधिनी श्रियं देवीमुपपये श्रीर्मा देवी जुषताम् कामसोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां दामिहोपहवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां तां वृणे आदित्यवर्णे तपसोऽतिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिम समृद्धिं च सर्वाणि ऋणुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करेषणीम् ईश्वरीं सर्वभूतानां दामिहोपहवये श्रियां मनसः काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रेदाम्यसः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कूले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लीदावस मे गृहे नीच देवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रपूतं गावो दास्योस्वान् विन्देयं पुरुषानः यः शुचिः प्रयतो दुर्वाजुः यादाजपर्वः सूक्तं पञ्चदशर्जं च श्रीकामः सततं जपेत् ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्मी नमः।